शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य दुरितवक्त्राद्या पारिषद्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतादं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्दकं कमर्चन्दप्राप्नयुर्मानवा शुभं को धर्म सर्वधर्माणां भवदः परमो मदः किं जगन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवै रक्षेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वयप्पिदा यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापकं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियोज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खपर्णन्तकी चक्रीति कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रदाङ्गपाणिरक्षोप्य इति नेत्रं त्रिसामासामगसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रपापक्षयार्थे सहस्रनामजपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तास्तनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयादरिनलिनगदाशङ्कपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वेदसुलनीलचन्द्रसूर्योचनेत्रे कर्णाभाषा शिरौ दौर्मुखमभिदगनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरगरगोभोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनभूषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सकारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ विश्वस्मै नमः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा
परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह वपु श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानोर्भूता निर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोकिताक्षप्रदर्दनः प्रभुदस्तिकगुप्ताम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेदा प्रजाभवः अगः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषागपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संविदः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुजिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रचतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदातिचक अनघो विजयो जेदा विश्वयोनि पुनर्वसुः उभेन्द्रो वामनप्रांशुरमोघशुचिरूर्जितः अदीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अदीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश वपु श्रीमान् अमे आत्मा महाधृत् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभः सुदभा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृक्सिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाजस्परिदुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहः संवर्तगो वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वविक्विभुः सत्कर्ता सत्कृतः साधु जघ्नोर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युजिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहत्रूपा शिपिविष्टप्रकाशनः ओजस्तेजो दुदिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगदस्सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाद पवन पावनौ नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगाधिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नकुशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतिदप्राणप्राणदो वासवानुजः अभानिन्दरधिष्ठानम् अप्रमेत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्युर्जनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अदुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सखः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्ति परमस्पष्टतुष्टः पुष्टः सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः
वैकुण्ठपुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शन काल परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावनस्ताणु प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामगः नक्षत्रनेमिर्नक्षत्रक्षमक्षामः समीहनः यज्ञ इज्यो महेजक्रदुःसत्रं सदाङ्गदिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोज्ञानमुत्तमं सुहृदः सुमुखः सूक्ष्मसुगोगः सुगदः सुकृत् मनोहरो जिदक्रोधो वीरबाहुर्विदारणः स्वापनस्वविशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सीरत्नगर्भोदनेश्वरः धर्मकुद्धर्मकृद्धर्मे सदसक्षरमक्षरम् अविज्ञादा सहस्रांशुर्किदादा कृतलक्षणः खभस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कबीन्द्रो भूरिदक्षिणः सोमपोमृतभः सोमः पुरुजित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशाखः सत्त्वदाम्पतिः जीवो विनयिदा साक्षी मुकुन्दो मिदविक्रमः अम्बोनिन्दरनन्दात्मा महोन्दिशयोन्दकः अजो महार्घस्वाभाव्यो जिदामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिभदृद्दशान्त्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदीं गुह्यो गभीरो गगनो गुप्तचक्रगदाधरः वेदास्वाङ्कोजितकृष्णो धुरः सङ्कर्षणच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली कलायुधः आदित्यो ज्योतिरादित्य सतिष्णुर्गतिसत्तमः सुधन्वा कण्ठपरशो दारुणो द्रविणपदः दिवस्पृट्सर्वदृग्व्यासो वाजस्परिदयो निजः त्रिसामा सामगः साम निर्वाणं भेषगं भिषगं सन्न्यासकृच्छमशान्तो निष्ठाशान्तिपरायणं शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः हनिवर्ती निवृतात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमदाम्बरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमालोकत्रयाश्रयः स्वक्षस्वङ्गशदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्न सर्वदक्षक्षूरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोगशोगनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युक्नौमिदविक्रमः कालनेमिनिः वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहाकरिः कामदेवः कामपालः कामिकान्तकृताकमः अनिर्देश वपु विष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रदुर्महायज्वा महायज्ञो महाकविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोदाहरणप्रियः पूर्णपूरयिदा पुण्यपुण्यकीर्तिनिरामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गदी सकृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवासस्य मुनः भूदा वासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोतपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशदाननः एको नैक सभा काकिं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवन्नो हेमाङ्गो वराङ्गच्चङ्गदाङ्गदीं वीरकाविशमशून्यो कृदाचीलचरञ्जलः अमानीमानदो मान्यो लोकस्वामीतलोकतृत् सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो वृषो दुदिधरः सर्वशस्त्रं प्रदाम्बरः प्रग्रहो निग्रहो व्यङ्गो नैगशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूहश्चतुर्गदिः चतुरात्मा चतुर्भावश्चतुर्भेदविधेतपात् समावर्तो निवृतात्मा दुर्जयो दुरिधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गलोकसारङ्गः सुदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महाक्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यः पावनो निलः अमृताशु मृदबभुः सर्वज्ञः सर्वतोमुखः
सुलभः सुहृदः सिद्धः शत्रुजिच्चत्रुतापनः नैग्रोदोदुम्बरश्वत्तच्चाणो नान्द्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैदा सप्तवाहनः अमूर्तिरनको चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कुचस्थूलो गुणभिन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कदिदो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दयमिदादमः अपराजितः सर्वसहो नियन्दा नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय सद्गतिर्ज्योतिः सुरुजित्कृतविद्बुभुः रविर्विरोचनः सूर्य सविता रविरोचनः अनन्दो हुतबुद्भोक्ता सुगदो नैगजोऽग्रजः अनिर्विण्णः सदा मर्षीलोगाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्ति कृत्स्वस्ति स्वस्ति बुत्स्वस्ति दक्षिणः अरौद्रौ कुण्डली चक्रि विक्रमूर्जितशासनः शब्दाधिका शब्दसः शिशिरः शर्वरीकरः अक्रूरप्पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीदभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिका पुण्यो दुःस्वप्ननाशनः वीरकारक्षणः सन्दो जीवनपर्यवस्थितः आनन्दरूपो नन्दश्रीजितवन्योर्भयापकः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्बुर्भुवो लक्ष्मीसुवीरो रुजिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दादा पुष्पः सप्रजागरः ऊर्ध्वगः सप्तदाचारः प्राणदप्रणवप्पणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिकः भुर्भुवः स्वस्तरस्तारः सविता प्रपितामहः यज्ञो यज्ञपरित्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यह्यगुह्य अन्नाद एव च आत्मयोनि स्वयं जादो वैखानः सामगायनः देवगीनन्दन स्रष्टाक्षिदीश पावनाशनः शङ्खबृन्नन्दगी चर्की शाङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध ॐ नम इति वरमाली गदीशाङ्गी शङ्की चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु वरमाली गदीशाङ्गी शङ्की चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु वरमाली गदीशाङ्गी शङ्की चक्री च नन्दगी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरिक्षतु श्रीवासुदेवो अभिरिक्षतु ॐ नम इति इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यनाम अशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभा प्राप्नुयात् किञ्चित् सौमूत्रे च मानवः वेदान्तगो ब्राह्मणः स्वक्षत्रियो विजयी भवेत् पश्योदनसमृद्धस्य क्षूत्रसुगममाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाः भक्तिमान् यः सदोताय शुचिगद्गदमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं यादि प्राधान्यमेव च अजलां श्रेय प्राप्नोति श्रेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान्मुच्येत भीदस्तु मुच्येदापन्न आपदः दुर्गान्यत्तितरत्याशु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यादि ब्रह्मसनातनं न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्म मृत्युञ्जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौस चन्द्रार्कनक्षत्रं कमर्शो दुर्महोदतिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षौरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्तनज्ञाहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयप्पीदरो देवा महाभूतानि दादवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्मजा
वेदाशास्त्राणि विज्ञानमेधस्तर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथद्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं फडेते इच्छत्पुरुषः श्रेयः सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्षं नदे यान्ति पराभवं नदे यान्ति पराभवम् ॐ नम इति श्री अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनरुक्तानां त्रादा भवजनार्दना श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नम इति श्रीव्यास उवाच वासनाद्वासुदेवस्य वासिदं भुवनत्रयं सर्वभूतनिवोऽसोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुत ॐ नम इति श्रीपार्वत्युवाच केनोपायेन लघुना विष्णुर्नाम सहस्रकं पठ्यते पण्डितः नित्यं स्तोतुमिच्छाम्यहं प्रभो श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ओं नम इति श्रीब्रह्म उवाच नमोऽस्तनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्नाय पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नम ॐ नम इति श्रीसञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशायश्च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णाशिथिलातपीता कोरेषु च व्याधिशो वर्तमानाः सत्कीर्तनारायणशब्दमात्रं निमित्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ नमो भगवते वासुदेवाय।